E गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं धृतं वच्मि सत्यं वच्मि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवा अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात् अवचोर्मात्पात् अवोदरात्मात् सर्वतो मां पाणिपाणि समन्तात् त्वम् त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं जायते सर्वं जगदिदं त्वत्नस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि त्वं गुणत्रयाधीतः त्वम् त्रयातीतः त्वं कालत्रयातीतः धारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः योगिनो ध्यानन्ति नित्यं त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्मा भूर्भुवसुवरो गणादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धीं दुलसितं तारेण रुद्रम् एतत् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तयरूपं बिन्दुपुत्तररूपं नादः संधानं संहिता सन्धिः सैषा गणेशविद्यागणनाय करिषिः निश्रग्गायत्री छन्दः नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तम्